देवैरपि तप्यन्ते च श्राद्धे सदोत्तरैः नमस्येऽहं पितॄन् स्वर्गे तप्यन्ते महर्षिभिः श्राद्धे मनोमयै भक्त्या भुक्तिमुक्तिमभीप्सुभिः नमस्येऽहं पितॄन् स्वर्गे सिद्धाः संतप्यन्ति यान् श्राद्धेषु दिव्ये सकलै उपहारे अनुत्तमैः नमस्येऽहं पितॄन् भक्त्या यच्यन्ते गुह्यकैरपि तन्मयत्वेन वाचद्भिः बुद्धिमात्यन्ते किं पराम् नमस्येऽहं पितॄन्मध्ये अत्यन्ते भूये सदा श्राद्धेषु श्रद्धयाभीष्टा लोकप्राप्तिप्रदायिनः नमस्येऽहं पितॄन् विप्रे अत्यन्ते भूये सदा वाञ्छिताभीष्टलाभाय प्रजापत्या प्रदायिनः नमस्येऽहं पितॄन् एव तप्यन्ते अरण्यवासिभिः वन्ये श्राद्धे यथाहारे तपो निर्धूतकिल्बिषैः नमस्येऽहं पितॄन् विप्रे नैष्टिकावर्तचारिभिः ये संयतात्महि नित्यं सम्प्रत्यन्ते समाधिभिः नमस्येऽहं पितॄन् श्राद्धे राजन्या संतर्पयन्ति यान् कव्येरशेषे विधिवल्लोकत्रयफलप्रदान् नमस्येऽहं पितॄन् वैश्ये अत्यन्ते भूये सदा स्वकर्माभिरते नित्यं पुष्पते धूपान्नवारिभिः नमस्येऽहं पितॄन् श्राद्धै ये सूत्रैरपभक्तितः संतप्यन्ते जगत्यत्र नाम्नाख्यातस्य कारणः नमस्येऽहं पितॄन् श्राद्धै पातलेया महासुरै संतप्यन्ते स्वदाहाराः त्यक्तदम्बामदैस्तथा नमस्येऽहं पितॄन् श्राद्धै अत्यन्त्ये ये रसातले भोगैरशेषे विधिवन्नागैः कामानभिप्सुभिः नमस्येऽहं पितॄन् श्राद्धैः सर्पैः सन्तर्पिता सदा तत्रैव विधिवन्मन्त्रा भोगसमन्वितैः पितृन्नमस्ये निवसन्ति साक्षात् एतेव लोकाचित् तदन्तरिक्षे महीतले याचसरादिपूज्याः ते मे प्रतीचन्तु महामयोपनीतम् पितृन्नमस्ये परमात्मभूताय वै विमाने निवसन्ति मूर्ताः ये जन्ति यानास्तमले मनोभिः योगीश्वराक्लेश विमुक्तिहेतुम् पितृन्नमस्ये दिव्ये च मूर्धा स्वधा भुजकाम्य फलाभिसन्धो प्रधानशक्ता सकलेप्सितानां विभुक्तिदायनभिसंहितेषु तृप्यन्ते तेऽस्मिन् पितरः समस्ता इच्छावतो ये प्रविदन्ति प्रदिशन्ति कामान् सरत्वमिन्द्रत्वमतोऽधिकं वासुतान् वसून् स्वानि बलं गृहाणि सोमस्य ये रश्मिषु एकबिम्बे शुक्ले विमाने च सदा वसन्ति तृप्यन्तु तेऽस्मिन् पितरुन्नतो ये गन्धादिना पुष्टमितो व्रजन्तु येषां तेग्नो हविषां च तृप्तिः ये भजन्ते विप्रशरीरसंस्थाः ये भुजन्ते विप्रशरीरसंस्थाः ये पिण्डदानेन मुदं प्रयान्ति तृप्यन्तेऽस्मिन् पितरुन्नतो यैः ये खड्गमासेन सुरैरभीष्टैः पृष्टैः कृष्णैः तिलैर्दिव्यमनोहरैश्च कालेन शाकेन महर्षिवर्या सम्प्रीणतास्ते मुदमत्र यन्तु काव्यान्यशेषानि च यान्यभीष्टान् अतीव शेषां ममरार्चितानां तेषां तु सन्निध्ये विहस्तु पुष्प गन्धान्न भोज्येषु मया कृतेषु दिने दिने ये प्रतिगृह्णातेच्छां मासान्तपूज्यं भुवि एष्टकासु ये वत्सरान्तेभ्युदये च पूज्याः प्रयान्ति ते मे पितरोत्र तृप्तिं सात्विजानां कुमुदेन्दुभासु ये क्षत्रियाणां च न वार्कवर्णाः तदा विसाम्ये कनकवदाता नीलिनिभा शूद्रजनस्य ये च तेस्मिन् नमस्त समस्त मम पुष्पगन्धा धूपान्नतोयादि निवेदनेन तवाग्निहोमे च न च यान्ति तृप्तिं सदा पितृभ्य प्रणतोऽस्मि तेभ्यः ये देव पूर्वाण्याति तृप्तिहेतोः अश्नन्ति काव्यानि शुभाहुतानि तृप्ताश्च ये भूतिसृजो भवन्ति
तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः रक्षांसि भूतान्यसुरांस्तु ततोग्रान् निर्नाशयन्त शिवं प्रजानाम् ताः सुराणां मम देषु पूज्य तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः अग्निष्वत्वा अग्निष्वात्ता बर्हिषद आज्याप सोमपास्तदा व्रजन्तु तृप्तिं श्राद्धेऽस्मिन् पितर तत्पिता मया अग्निष्वत्ताः पितृगणाः प्राचीं रक्षन्तु मेदिशं तदा बर्हिषदा पान्तु याम्यां ये पितरस्मृताः प्रतीच्या माज्यपाः तद्वदुदीचीमपि सोमपाः रक्षो भूतपिशाचेभ्यः तदैव सुरतोषतः सर्वतश्चादिपस्तेषां यमो रक्षां करोतु मे भुगाराध्यो धर्मो धन्य सुबाननः भूतिदो भूतिः पितॄणां ये गणा नव कल्याण कल्यता कर्ता कल्यतराश्रयः कल्यता हेतुरनगः षडिमेते गणा स्मृताः वरोवरेण्यो वरदः पुष्टदस्तुष्टिदस्तदा विश्वपाता तदा दाता सप्तैवेते तदा गणाः महान् महात्मा महितो महिमावान् महाबलः गणाः पञ्च तदैवैते पितॄणां पापनाशनः सुखदो धनदाश्चान्यो धर्मदोन्यश्च भूतितः पितॄणां कद्यते चेति तदा गणचतुष्टयम् 31 पितृगणायैर्व्याप्तमखिलं जगत् ते मेनो तृप्तास्तु यशन्तु यश्चन्तु च सदा।